क्षीरेण प्रक्षाल्य विरवदाय क्षीरघृतपाणिना द्विरुपस्तीर्य साम्राज्यमिति शिरसि निक्षिपेत्। ॐ प्रजापतिस्त्रियां यशः मुष्कयोरजधात्सवम् कामस्य तृप्तिमानन्दं तस्याग्ने भाजयेहमा मोदः प्रमोद आनन्दः मुष्कयोर्निहितः सवः तृप्त्वेव कामस्य तृप्याणि दक्षिणानां प्रतिग्रहे मनसश्चित्तमाकूतिं वाचः सत्यमसेमहे पशूनां रूपमन्नस्य यशश्रीसृगितां मयि यथाहमस्या तृप्तग्स्त्रियै पुमान् यथास्यै तृप्यते पुंसि प्रिये प्रिया एवं भगस्य तृप्याणि यज्ञस्य काम्यः प्रियः ददामीत्यग्निर्वदते हन्तेः वायुरादत् हन्तेति सत्यं चन्द्रमा आह आदित्यः सत्यमोमिति आपस्तत् सत्यमाभरन् यशो यज्ञस्य दक्षिणा। ॐ साम्राज्यं भोज्यं स्वाराज्यं वैराज्यं पारमेष्यगुं राज्यं महाराज्यमाधिपत्यमयम्। ॐ श्रियो मे कामः समृध्यता धर्मो मे कामः समृध्यता पशवो मे कामः समृध्यता यज्ञो मे कामः समृध्यता। ॐ ध्रुवन्ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवन्त इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवम्। अक्षदारोपणमुहूर्तः सुमुहूर्तोऽस्पति भवन्तो महान्तो अनुगृह्णन्तु। रोपणमुहूर्तः मुहूर्तोऽस्तु। जय बोलो रामचंद्र भगवान की, राजित सीता माई की, लक्ष्मण स्वामी की, पवन सुत हनुमान की जय। श्री राम। जय श्रीराम। भद्राद्रि राम गोविंद भक्त रामदास वरद गोविंद। गोविन्द।